क्लाम्बरधरं विष्णुं शशिवर्णं शुभ्रं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रियः कुरूणामधिपस्य पालनीं प्रजासु वृत्तिं यमयुं तवेदितुं सवर्णिलिङ्गी विदितः समायजौ युधिष्ठिरं द्वैत द्वैतवदेरः नेचर निसर्गदुर्बोधमबोधविक्लवाः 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 क्व भूपतीनां चरितं क्व जन्तवः क्व भूपतीनां चरितं क्व जन्तवः क्व भूपतीनां चरितं क्व जन्तवः तवानुभावोऽयमवेदि यन्मया तवानुभावोऽयमवेदियन्मया तवानुभावोऽयमवेदियन्मया निगूढतत्त्वं न यवर्तमविद्विषाम् निगूढतत्त्वं न यवर्त्मविद्विषां निगूढतत्त्वं न यवर्त्मविद्विषाम् निसर्गदुर्बोधम् अबोधवि बोधविक्लवाः बोधविक्लवाः अबोधविक्लवाः क्वः भूप क्व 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 भूपतीनां चरितं क्व जन्तवः तव अनुभवः अयम् अनुभावः अनुभावः अयम् अवेदि यन्मयाः यन्मया यत् मया यत् मया निगूढतत्त्वं नयवर्त्म विद्विषाम् वे अवेदि अवेदि नाम ज्ञातवान् कया अवेद केन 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 अवेदि मया अवेदि कः किम किमवेदि किम अवेदि अयम् अनुभावः किमवेदि निगूढतत्त्वं नयवर्तम नयवर्त्म नयवर्तम कथं भूतं नयवर्त्म कथं भूतं निगूढतत्त्वम् अथवा एकं निमिषम् तावदेव केषां नैवर्तम विद्विषां नैवर्तम विद्विषां निगूढत्वं नैवर्तम यत् मया अवेदि तत् तव अनुभावः अनन्तरं अबोधविक्लवाः जन्तवः क्व निसर्गदुर्बो भूपतीनां निसर्गदुर्बोधं चरितं क्व अबोधविक्लवाः जन्तवः क्व भूपतीनां निसर्गदुर्बोधं चरितं क्व मया यत् निगूढतत्त्वं विद्विषां नयवर्तम अवेदि अथवा विद्विषां निगूढतत्त्वं नयवर्तम अवेदि तत् तवानुभवः तवानुभवः अयम् अनुभवः न उक्त्वा तदित्यपेक्षया अयं तव अनुभवः यत् मया इति। अयं तव अनुभवोऽयम् अथवा अन्ते तवानुभवोऽयम् अयं तवानुभवः अस्ति
बोधविक्लवाः जन्त अबोधविक्लवाः जन्तवः क्व बोधविक्लवाः जन्तवः क्व भूपतीन् निसर्गदुर्बोध चरितं भूपतीनां निसर्गदुर्बोधं चरितं क्व भूपतीनां निसर्गदुर्बोध चरितं क्व यत् मया निगूढतत्त्वं विद्विषां निगूढतत्त्वं नयवर्त्म अवेदी विद्विषां निगूढतत्त्वं नयवर्त्म अवेदि तव अयं अनुभवः तव अयं अनुभवः तव एव अनुभवः हम्म, अयं तव अनुभवः हम्म। तर्हि एतावत्पर्यन्तं बहु उक्तवान् अहं मां न भवान् किं पीडयितुं शक्नोति अहं यत् सत्यमस्मि तत्सर्वं वदामि सो देर् केन् बि अ टोन् आफ् this can be interpreted to a tone of overconfidence or being என்ன சொல்றது being overconfident or something like that disobedient and etc so therefore he is now expressing his obedience his humbleness he's telling that this is all I am no one to actually tell you all this किमर्थमहं गतवान् इत्युक्तौ तत्सर्वं ज्ञातुं शत्रूणां यत् कार्यमस्ति तत्सर्वं ज्ञातुमहं गतवान् तद् यद्यदस्ति तत् अहं वक्ष्यामि इत्यपि उक्तवान् तावता एवं न चिन्तनीयम् अहम् उपदेष्टा भवान् उपदेश्यः that I am teaching you and you are learning don't feel like that यद्यदिदानीं मया वक्तव्यमस्ति तत्सर्वं भवत् अनुग्रहवशादेव इदं सर्वं ज्ञातवान् I was trained therefore I am able to deliver this it's not because of my own expertise or something that I am having naturally it is only because of your training so therefore he is expressing his humility अबोधविक्लवाः जन्तवः क्व सो अबोधविक्लवाः अबोधः नाम किम् अज्ञानम् अज्ञानेन तिरस्कृताः विक्लवाः नाम अज्ञानसम्बद्धाः so people with अज्ञान जन्तवः क्व पामराः कुत्र so पामरजनाः नाम laymen so laymen actually don't know actually what's happening in the higher level unless and until you are given a particular kind of a training you cannot understand things that happen in a very higher level layman is very much entangled in their own day-to-day problems and day-to-day issues they cannot normally come above what they are and perceive what's happening globally or what's happening in the highest level of leadership and etc so for a layman to actually interpret and infer what another spying is essentially what you are collecting information you need to infer what's going to happen so it's like you are acting like a layman but you have to understand what's the king actually thinking through what's happening on the street so it is not a layman's actually game to play एवं खलु तर्हि अबोधविक्लवाः जन्तवः क्व पामरजनाः कुत्र सन्ति क्व is a question where are we where are you kind of a thing निसर्गदुर्बोधं भूपतीनां चरितं क्व चरितं नाम जीवनं तेषां चरितम् आचरणं यदस्ति भूपतीनां राज्ञां निसर्गदुर्बोधं निसर्गः नाम naturally सहजतया एव दुर्बोधम् अत्यन्तं कठिनं ज्ञातुं तर्हि निसर्गदुर्बोधं भूपतीनां चरितं क्व अबोधविक्लवाः जन्तवः क्व where is the the kind of life that they actually live which is so complicated in nature with so much of protocols and etc and where are we as a layman where am I so it's निसर्गः नाम निसर्ग इत्यस्य सहजम् इत्यर्थः सहजतया दुर्बोधं
दुर्बोधम दुःखेन बोद्धुं शक्यम्. It is very hard to understand. Naturally, it is very hard to understand. What is very hard to understand? भूपति भू नाम चरितम्. किन्तु एवम् अस्ति चेदपि यत् मया विद्विषां निगूढतत्त्वं नयवर्त्म. विद्विषां नाम शत्रूणां शत्रूणां दुर्योधनादीनां यत् नयवर्त्म. So, in order to, so there is something called as a Shadgunya Prayoga. So how does any government or a king actually perform their duties? There will be certain things. In all these things, there can be classified, categorized, and etc. One is called a Shadgunyam. Shadgunyam is 6 elements. Sandhi, Vigraha, Yanani, Samsthapya, Asanamevacha, Dvaidhibhavascha Vigneyaha, Shadgunyaha, Niti Vedinam. So there are 6 elements. Sandhi, Vigraha, Yanam, Samsthapanam, Asanam, and Dvaidhibhava. So Sandhi is actually having a diplomatic, this thing. Vigraha is again one kind of, so we'll not go into detail into that now. So therefore, there are 6 elements essentially that can be categorized to be one of the functions of a king, right? Idam nayavartma tada nigudha tattvam. It's very hard to know. Nigudha tattvam. Tasya tattvam atyantam nigudham asti. Nigudham nama, it is very deep. Nigudham and secret also. Tattvam. The नयवर्तमान इति understand nayavartma nama shadgunya prayoga. okay Shadgunya. Vartma is actually way. Naya is what? Neither nayaha. to rule The way to rule can be called as nayavartama. The way that they are ruling, it's very hard to know. Yadyad maya avedi. Yanmaya avedi. Whatever I have known, avedi, jnatavan, tava anubhavaha ayam. Tava anubhavaha. So it is only because of your competence. Anubhavaha means samarthyam. Anubhavaha is experience. Anubhavaha is samarthyam. Because of your capability, what is your capability? Training and maintaining spies like me. Because of that ability that I am able to perform my duty as a spy. It is not because of my natural expertise, but because of your benevolence that I got this ability in me, due to which I am able to express to you what's ever happening in the other, iti. So therefore, before starting whatever he's going to say, until now it's been more like a background setting. निसर्ग दुर्बोधम अकारांत पुंलिंग निसर्ग अकारांत नपुंसकलिंग निसर्ग दुर्बोधम दुर्बोध शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं द्वितीया वा प्रथमा विभक्ति प्रथमा विभक्ति वा खलु प्रथमा विभक्ति एकवचनान्तं रूपम् अबोध विक्लवाः अकारान्त पुंलिंग अबोध विक्लव शब्दस्य प्रथमा विभक्ति बहुवचनान्तं रूपं क्व अव्ययपदं भूपतीनां इकारान्त पुंलिंग भूपति शब्दस्य प्रथमा षष्ठी विभक्ति बहुवचनान्तं रूपं चरितम् अकारान्त नपुंसकलिंग चरित शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं क्व अव्ययपदं जन्तवः उकारान्त पुंलिंग जन्तु शब्दस्य प्रथमा विभक्ति बहुवचनान्तं रूपं तव दकारान्त त्रिषुलिंगेषु युष्मत् शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपम् अनुभावः अकारान्त पुंलिंग अनुभाव शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपम् अयं मकारान्त पुंलिंग इदं शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपम् अवेदि विदधातोः लकारे लङ् लकारे भूतेलुङ् भूतेलुङ् कर्मणि भूतेलुङ् कर्मणि
प्रथमपुरुष एकवचनान्तं रूपं यत् अव्ययपदं मया मक् दकारान्त त्रिषु अस्मत् शब्दस्य तृतीयाविभक्ति एकवचनान्तं रूपं निगूढतत्त्वम् अकारान्त नपुंसकलिङ्ग निगूढतत्त्वशब्दस्य प्रथमाविभक्ति एकवचनान्तं रूपं नयवर्त्म नकारान्त नपुंसकलिङ्ग नयवर्त्मन् शब्दस्य प्रथमाविभक्ति एकवचनान्तं रूपं विद्विषाम् षकारान्त पुंलिङ्ग विद्विष शब्दस्य विश् षष्ठी विभक्ति बहुवचनान्तं रूपं जी சரிதம் வந்து நபும்சகலிங்க பிரதமா प्रथमा निसर्ग दुर्बोधम निसर्गेण दुर्बोधम निसर्ग दुर्बोधम तृतीया तत्व अबोध विक्लवाः अबोधेन नबोधः अबोधः अबोधेन विक्लवाः अबोध विक्लवाः अनुभवस्य भावः अनुभावः अनुगतः भावः अनुभावः अनुगतः भावः अनुभावः निगूढतत्त्वं निगूढं तत्त्वं यस्य तत् निगूढतत्त्वं. So here it is बहुव्रीहि, right? Right. निसर्गदुर्बोधमबोधविक्लवाः क्व भूपतीनां चरितं क्व जन्तवः तवानुभवोऽयमवेदियन्मया निगूढतत्त्वं नयवर्त्म विद्विषाम्.